श्री हरि शरणम। आप सभी को जय श्री राधे, जय श्री कृष्णा। अगर आप कर्मकांड, पूजा मंत्र विधि, स्तोत्र, व्रत कथा व सनातन धर्म से जुड़ी समस्त जानकारी प्राप्त करना चाहते हैं तो इस YouTube चैनल को अभी सब्सक्राइब करें। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते प्रथमे स्कन्धे पंचमो अध्यायः। सूत उवाच अथ तं सुखमासीन उपासीनं बृहच्छ्रवाः देवर्षिः प्राह विप्रर्षिं वीणापाणिः स्मयन्निव। नारद उवाच पाराशर्य महाभाग भवतः कच्चिदात्मना परितोष्यते शारीर आत्मा मानस एव वा। जिज्ञासितं सुसम्पन्नमपि ते महदद्भुतं कृतवान् भारतं यस्त्वं सर्वार्थपरिबृंहितं। जिज्ञासितमधीतं च यत्तद् ब्रह्म सनातनम् अथापि शोचस्यात्मानमकृतार्थ इव प्रभो। व्यास उवाच अस्त्येव मे सर्वमिदं त्वयोक्तं तथापि नात्मा परितुष्यते मे। तन्मूलमव्यक्तमगाधबोधं पृच्छामहि त्वात्मभवात्मभूतं। स वै भवान् वेद समस्तगुह्यमुपासितो यत्पुरुषः पुराणः। परावरेशो मनसैव विश्वं सृजत्यवत्यतिगुणैरसङ्गः। त्वं पर्यटन्नर्क इव त्रिलोकी मन्तश्चरो वायुर्वात्मसाक्षी। परावरे ब्रह्मणि धर्मतो व्रतैः स्नातस्य मे न्यूनमलं विचक्ष्व। श्रीनारद उवाच भवतानुदिनानुदितप्रायं यशो भागवतो मलं येनैवासो न तुष्येत मन्ये तद्दर्शनमखिलं। यथा धर्मादयश्चार्था मुनिवर्यानुकीर्तिताः न तथा वासुदेवस्य महिमा ह्यनुवर्णितः। न यद्वशश्चेत्र पदं हरेर्यशो जगत्पवित्रं प्रगृहीत करहिचित् तद्वा यशं तीर्थमुशन्ति मानसा। न यत्र हंसाः निरमन्त्युशिक्षया तद्वाग्विसर्गो जनतागविप्लवो यस्मिन् प्रतिश्लोकमवध्यवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि यच्छृण्वन्ति गायन्ति गृह्णन्ति साधवः। नैष्कर्म्यमप्यच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनं। कुतः पुनः शाश्वतभद्रमीश्वरे न चार्पितं कर्म यदप्यकारणम्। अथो महाभाग भवान् मोगदृक् शुचिस्रवासात्यरतो धृतवृतः। उरुक्रमस्याखिलबन्धमुक्तये समाधिना नो स्मरताद्विचेष्टितं। ततोऽन्यथा किञ्चन यद्विवक्षतः पृथग्दृशस्तत्कृतरूपनामभिः। न कोत्रचित् क्वापि च दुःखिता मतिर्लभेत वाताहतनोरिवास्पदम्। जुगुप्सितं धर्मकृतेऽनुशासतः स्वभावरक्तस्य महान् व्यतिक्रमः। यद्वाक्यतो धर्म इति तरः स्थितो न मन्यते तस्य निवारणं जनः। विचक्षणो स्यार्हति वेदितुं विभो रनन्तपारस्य निवृत्तितः सुखम्। प्रवर्तमानस्य गुणैरनात्मनस्ततो भवान् दर्शय चेष्टितं विभोः।
त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेर्भजन्न पक्वोऽथ पतेत् ततो यदि यत्र क्व वा भद्रमभूद्यमुष्या किं को वार्थ आप्तो भजतां स्वधर्मतः तस्यैव हेतोः प्रयतेत कोविदो न लभ्यते यद्भ्रमतामुपरि यदा तल्लाभ्यते दुःखवदन्यता सुखं कालेन सर्वत्र गभीरहंसा न वै जनो जातु कथञ्चन व्रजेन् मुकुन्दसेव्यन् यवदङ्गसंसृतिम् स्मरन् मुकुन्दाङ्घ्र्युपगूहनं पुनर्विहातुमिच्छेन्नरसग्रहो यतः इदं हि विश्वं भगवानिवेतरो यतो जगत्स्थाननिरोधसम्भवाः तद्धि स्वयं वेद भवांस्तथापि वै प्रादेशमात्रं भवतः प्रदर्शितम् त्वमात्मनात्मानमवेह्यमोघदृक् परस्य पुंसः परमात्मनः कलाम् अजं प्रजातं जगतः शिवाय तन्महानुभावाभ्युदयोऽधिगण्यताम् इदं हि पुंसस्तपसा श्रुतस्य वा स्विष्टस्य सूक्तस्य च बुद्धिदत्तयोः अभ्युच्युतोऽर्थः कविभिर्निरूपितो यतोत्तमश्लोकगुणानुवर्णनम् अहं पुरातीत भवे भवं मुने दास्यास्तु कास्याश्चन वेदवादिनां निरूपितो बालक एव योगिनां शुश्रूषणे प्रावृषनिर्विविक्षताम् ते मय्यपेताखिलचापलेर्भके दान्ते धृतक्रीडनकेऽनुवर्तनी चक्रुः कृपां यद्यपि तुल्यदर्शनाः शुश्रूषमाणे मुनयोऽल्पभाषिणी उच्छिष्टलेपाननुमोदितो दुजैः सकृत्स्म भुञ्जे तदपास्तकिल्बिषः एवं प्रवृत्तस्य विशुद्धचेतसस्तद्धर्म एवात्मरुचिः प्रजायते तत्रान्वहं कृष्णकथा प्रगाय तामानुग्रहेणा शृण्वं मनोहराः ताः श्रद्धया मेनुपदं विशृण्वतः प्रियश्रवस्यङ्गममा भवद्रुचिः तस्मिंस्तदा लब्धरुचिर्महामुने प्रियश्रवस्याखलितामतिर्मम ययाहमेतत्सदसस्त्वमायया पश्ये मयि ब्रह्मणि कल्पितं परे इत्थं शरत्प्रावृषिकावृतो हरेर्विशृण्वतो मेनुशवं यशोमलं संकीर्त्यमानं मुनिभिर्महात्मभिर्भक्तिः प्रवृत्तात्मरजस्तमोपः तस्यैवं मेनुरक्तस्य प्रसृतस्य हतैनशः श्रद्दधानस्य बालस्य दान्तस्यानुचरस्य च ज्ञानं गुह्यतमं यत्तत् साक्षात् भगवतोदितम् अनुभवोचन गमिष्यन्तः कृपया दीनवत्सलाः येनैवाहं भगवतो वासुदेवस्य वेधसः मायानुभावमविदं येन गच्छन्ति तत्पदम् एतत् संसूचितं ब्रह्मस्तापत्रयचिकित्सितं यदीश्वरे भगवते कर्मब्रह्मणि भावितम् आमयो यश्च भूतानां जायते येन शुभ्रता तदेव ह्यामयं द्रव्यं न पुनाति चिकित्सितम् एवं नृणां क्रियायोगाः सर्वे संसृतिहेतवः ता एवात्मविनाशाय कल्पन्ते कल्पिताः परे यदत्र क्रियते कर्म भगवत्परितोषणं ज्ञानं यत्तदधीनं हि भक्तियोगसमन्वितं कुर्वाणा यत्र कर्माणि भगवत्शिक्षया सकृत गृह्णन्ति गुणनामानि कृष्णस्यानुस्मरन्ति च नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रद्युम्नाय निरुद्धाय नमः संकर्षणाय च
इति मूर्त्या विधानेन मन्त्रमूर्तिर्ममूर्तिकं यजते यज्ञपुरुषं सा सम्यक् दर्शनः पुमान् इमं स्वनिगमं ब्रह्मन् न वेत्तमदनुष्ठितम् अदानमे ज्ञानमैश्वर्यं स्वस्मिन् भावं च केशवः त्वमप्यदभ्रश्रुतविश्रुतं विभोः समाप्यते येन विदाम्बुभूषितम् आख्याहि दुःखैर्मुहुरर्दितात्मनां संक्लेश निर्वाणमुशन्ति नान्यथा। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथम स्कंधे व्यासनगर संवादिनां पंचमोस्तवः श्रीकृष्णाचरण कमलार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः।